संस्कृताय मित्राणि सम्प्रति वार्ताः श्रूयन्ताम्। नूतने ध्वजचिह्ने अनावृते नवदेहली देशे सर्वोच्च न्यायालयस्य प्रारम्भो भूत्वा 75 वर्षाणि जातानि इति स्मरणे राष्ट्रपतेः द्रौपदी मुर्मुवर्या सर्वोच्च न्यायालयस्य नूतनध्वजं नूतनं चिह्नं च अनावरणम् अकरोत्। न्याय प्रजाप्रभुत्वयोः संकेतयुते नूतन ध्वज चिह्ने विमोचिते एतद् द्वयमपि राष्ट्रीय सौंदर्य तंत्रज्ञान संस्था अरचयत्। नूतन ध्वजे अशोक चक्रम सर्वोच्च न्यायालयस्य भवनं संविधान चित्रम च वर्तन्ते। प्रिय श्रोतारः, अग्रिम वार्तां वयं पुनः शृणुमः। भगवद्गीता धर्मं रक्षति। मैसूरु भगवद्गीता भारतदेशस्य धर्मं रक्षति। सर्वैः विद्यार्थिभिः भगवद्गीता कंठपाठः कर्तव्यः एवं स्मरण शक्तिः वर्धते। बालकेभ्यः सञ्चारदूरवाणी न दातव्या, तया समस्यापव्ययो भवति इति परमपूज्या मैसूरु अवधूत दत्तपीठस्य श्री श्री गणपति सच्चिदानंद महास्वामिनः अब्रुवन्। कर्नाटक राज्य भजना स्पर्धायाः बहुमान वितरणं कृत्वा एवं अवोचत्। हुब्बळ्ळी नगरस्य चिन्मय विद्यालय प्रथमं बहुमानम् अलभत। मैसूरु नगरस्य डीएवी पब्लिक स्कूल द्वितीयं। बेंगलुरु नगरस्य राष्ट्रोत्थान विद्या केन्द्रं प्रथमं। बीईएस मॉडेल कॉन्वेंट मंगलूरु शारदा विद्यालय च द्वितीयं। बल्लारी ड्रीम वर्ल्ड स्कूल तृतीयं बहुमानं च लभन्त। प्रिय श्रोतारः बन्धवश्च अग्रे नूतन वार्तां पुनः वयं शृणुमः। आदर्श सेवा रत्न प्रशस्ति प्रदानं मैसूरु अत्र श्री गणपति सच्चिदानंद आश्रमस्य नादमण्डपे भानुवारे आदर्श सेवा संघेन अस्य वर्षस्य आदर्श सेवा रत्न प्रशस्ति प्रदानोत्सवः आयोजितः। विश्रांत न्यायमूर्तिः श्री एन कुमारः कृष्ण राज्यक्षेत्रस्य विधानसभा सदस्य श्रीवत्स भूतपूर्व मंत्री श्री आर.वी. देशपांडे च गण्यातिथयः आसन्। श्री दत्त विजयानंद स्वामिनां सन्निधौ साधकेभ्यः आदर्श सेवा रत्न प्रशस्ते, प्रतिभाशालिभ्यः आदर्श प्रतिभा रत्न प्रशस्ते, आदर्श युवक प्रतिभा रत्न प्रशस्तिश्च व्यतीर्यन्त। सुधर्मा पत्रिकायाः गौरव प्रधान संपादक विद्वान् डॉक्टर एच.वी. नागराज राव आदर्श सेवा प्रशस्तिं समारंभे स्वीकृतवान् इति निवेदयितुं मोमुद्यामहे। प्रिय श्रोतारः बन्धवश्च अग्रिम वार्तां वयं पुनः। तालिबान विरुद्ध महिलाक्रोशः। काबुल महिलाः सार्वजनिकरीत्या मुखावरणं विना न दृश्येरन्। सार्वजनिक स्थलेषु गीतं न गायेयुः इति आदीन् कठिन नियमान् तालिबान सर्वकारः करोति। इदानीं तालिबान प्रशासनं विरुद्ध अफगानिस्तानस्य महिलाः बहिरंग रूपेण आक्रोशं व्यक्त्य कुर्वन्। तैबा सुलेमान नामिका महिला दर्पणस्य पुरतः स्वालङ्कारं कुर्वती तालिबान विरुद्ध गायन्ती वर्तते। एतादृशम् एक्स माध्यमे प्रसार्य यूयं मम ध्वनिं नग्ना इति चिन्तयन्तु परम् अहं स्वातन्त्र्यगीतं गायन्ती अस्मि इति असूचयत्। नदीजले अवतरणम् इति स्पर्धा अग्रे। प्यारेश नगरे सीन नद्याः जलं महद्दृष्ट्या बहुकलुषितम् अभवत्। सीन नद्याः जलम् अनेन भानुवासरे प्रचाल्यमानायाः प्यारालिम्पिक्स् क्रीडा स्पर्धानां मध्ये ट्रायथ्लान् अग्रे सारिता। शुक्र शनिवासरयोः प्यारिश नगरे महती वृष्टिः अभवत्। तस्मात् नगरस्य अन्यान्यभागानां त्याज्य जलं नदीं प्राविशत्। जले विद्यमानानां सूक्ष्मरोगाणूनां स्तरोऽपि वर्धितः इति ट्रायथ्लान् स्पर्धायाः आयोजकाः अग्रे सारणस्य निर्णयं स्वीकुर्वन्। कलुषितजलस्य सेवनेन केचन क्रीडालवः अस्वस्था अपि
स्वामा भवन प्रिय श्रोतार अग्रे सराव वायु भार पतनम अमरावती आंध्र प्रदेश से उत्तर बंगाल खाते वायुभार पतनम संजातमिति आंध्र प्रदेश ओडिशा प्रांतयो नैकेषु प्रदेशेषु दिनद्वयं झंझावात सहिता महती वृष्टिर्भविता इति भारतीय वातावरण विभागः शुक्रवासरे सूचयत् वायुभार पतन कारणात् मारुताः शुक्रवासरे प्रातांध्र प्रदेशम् ओडिशां च प्राप्नुवन्ति तदा महती वृष्टिः सञ्जायते समयेऽस्मिन् 340 किलोमीटर वेगेन वायुवात् एतन्मध्ये केरलेऽपि वर्षारभट्टी आरब्धा इति सप्तसु मण्डलेषु पूर्वजागृतिः कृता वर्तते श्रोतारः अग्रिमवार्तां वयं पुनः ध्यानेन शृणु काश्मीर सीम्नि प्रवेशे उग्रत्रयं निहितं श्रीनगरम् जम्मू काश्मीर से कुपवारा मंडले सीमा नियंत्रण रेखायाः द्वारा अन्तः प्रवेष्टुं प्रयत्नं भद्रता दलीयाः विफलं कृत्वा त्रीन् उग्रान् अघ्नन् कश्चन उग्रः तङ्दार कार्याचरणे हतः आसीत् अन्यत् द्वयं मछेल कुपवारा प्रदेशयो अन्तःप्रवेशस्य विरोधि कार्याचरणे हतम् ताभ्याम् एके सप्तचत्वारिंशत् शुण्डिद्वयं शुण्डिः चत्वारि करस्फोटकानि अन्यवस्तूनि च वशीकृतानि इति चीनार्कूटतलम् अकथयत् सम्पूर्णा वार्ता सर्व अत्रैव समाप्यते प्रिय श्रोतारः मिलामः पुनः अभिनववार्ताभिः सह श्वः तावत् मंगलम भवतु नमः संस्कृताय जय तु संस्कृतम जय तु भारतम साथियों पहली बार आप चैनल को देख रहे होंगे तो सब्सक्राइब कर लेंगे वही लाइक बटन ऑन करेंगे नमः संस्कृताय।